श्रीगुरुभ्यो नमः। हरिः ओम्। गणनां त्वा गणपतिगुं हवामहे कविं कवीनाम् उपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणाम् ब्रह्मणस्पतः न शृण्वन्नोतिभिः सेदसाधनम्। प्रणो देवी सरस्वती वाचेभिर्वाजिनीवते धीनामवित्रयवतो गणेशाय नमः। सरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः दशम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्तिः। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्वितं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवभक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरात् अवदक्षिणात् अवचोर्ध्वात् अवाद्धरात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठते सर्वं जगदिदं त्वयि लयमेष्यते सर्वं जगदिदं त्वयि प्रत्येते। त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः सुवरों। गणादीं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारः परतरः अर्धेन तुलसितं तारेण ऋद्धम् एतत्तव मनुस्वरूपम्। यकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्च आन्त्यरूपम् बिन्दुरुत्तररूपम् नाथः सन्धानम् सगुंहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निच्छ्रुद्गायत्रे छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि
तन्नो प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमन्कुशधारिणं रथं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोधरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुभोजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं तशिष्ट्यादो प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां परः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदरा एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः ॐ हर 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 ॐ नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्घाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे भदाय च दूरे भदाय च नमो अन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च कुल्याय च नमः आर्याय च भार्याय च नमः प्रथरणाय चोत्तरणाय च नमः आथार्याय च लाभ्याय च नमः षष्ठ्याय च फैन्याय च नमः सिंहत्याय च प्रवाख्याय च ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् सञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे श्रेमश्च मे धृतिश्च मे पुष्पञ्च मे महश्च मे संविश्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे श्रीरञ्च मे लयश्च मरुतञ्च मे अमृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवातुश्च मे दीर्घायुध्वञ्च मे नमित्रञ्च मे भयञ्च मे सुखञ्च मे शयनञ्च मे सूषा च मे सुधिनञ्च मे ॐ शान्ति शान्ति शान्तिः स्वस्ति प्रजाभ्यां परिपालयन्त्यां न्यायेन मार्गेण महीं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु ॐ शान्ति शान्ति शान्तिः श्रीगुरुभ्यो नमः हरिः भजुरे गणनाथं भजुरे भजुरे गणनाथं भजुरे गणनाथं अभयप्रदायक आनन्ददायक अभयप्रदायक आनन्ददायक शिवनन्दनं भजुरे
जगदीश्वरी दया करो
जगदीश्वरी दया करो माँ, शिवशंकरी कृपा करो माँ, शिवशंकरी कृपा करो माँ, कृपा करो माँ, ईश्वरी रक्षा करो माँ, रक्षा करो माँ, ईश्वरी भला करो माँ, शंकरी कृपा करो माँ, कृपा करो माँ, शंकरी कृपा करो माँ, कृपा करो माँ, जगदीश्वरी दया करो माँ, भला करो माँ, जगदीश्वरी दया करो माँ, शिवशंकरी कृपा करो माँ, शंकरा सदाशिवा चंद्रशेखरा शंकरा सदाशिवा चंद्रशेखरा चंद्रशेखरा साई शंकरा वीरकंठ शूलधारी साई शंकरा विग्रहारी साई शंकरा चंद्रशेखरा सत्यसाई शंकरा शिवा चंद्रशेखरा हे नंदलाला हे ब्रजबाला हे नंदलाला हे ब्रजबाला आखन तोरा यशोदा के बाला, आखन तोरा यशोदा के बाला, वृंदावन के गोकुल बाला, गोकुल बाला, ओ करो है साई नंदलाला, आखन तोरा यशोदा के बाला, आखन तोरा यशोदा के बाला, माखन तोरा यशोदा
कृष्ण मोहन कृष्ण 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 जय गोपाला जय गोपाला गोपाला जय गोपाला गो जय राधे गोविंद गोपाला जय गोपाला जय गोपाला समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु
शांति शांति शांति। जय बोलो भगवान श्री सत्य साई बाबा जी की।